नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्य पशूनां पतये नमो। नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो। नमो बभ्लुशाय विव्यादिने नानां पतये नमो। नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो। नमो भवस्य हेचै जगतं पतये नमो। नमो रुद्राय तथा विने क्षेत्राणां पतये नमो। नमः सूताय हन्त्याय वनानां पतये नमो। नमो रोहिताय स्तपतये वृक्षाणां पतये नमो। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो। नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो। नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो। नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। ॐ श्रीमहागणाधिपतये नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमण्यवभूतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यातयिषु शिवतमा शिवं बभूव ते धनुः। शिवा शरव्याया तव तया नो रुद्रं मृडय। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिसन्ताभिचाकशीः। यामिषुं गिरिसन्तहस्ते बिभर्ष्यस्तवे शिवां गिरित्रतां कुरु माहिगुंसीः पुरुषं जगत्। शिवेन वचसा त्वा गिरिसा च वदामसि। यदा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्। अद्य वोचदधिवक्ता प्रथमो दैव्यो भिषक्। अहिगुं च सर्वान् जम्बयन् सर्वा च यातु धान्यः। असौ यस्ताम्रो अरुणभूत बभ्रुः सुमङ्गलः। ये चेमागं रुद्रा अभितो दिक्षु श्रिता सहस्रसो वैशागं हेडयीमहे। असव्यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिन्नः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अदो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्मियोर्जां। याच्च ते हस्त इषवपराता भगवो वप। अवतच्च धनुष्मघं सहस्राक्षः सते निशीर्य शल्यानां मुखा शिवो नः सुमना भव। विज्यं धनुः कपर्दिनो विशल्यो बाणवाघम् उत। अनेसन्नस्येषव आबुरस्य निषङ्गधिः। या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्त्वमयस्मया परिभुज। नमस्ते अस्त्वायुधायानातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। परितो धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अधोय इषुदिस्तवारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः।